श्रीगणेशाय नमः श्रीमण्डुसिंहसरस्वत्यै नमः श्रीपादश्रीवल्लभाय नमः ॐ श्रीपादश्रीवल्लभत्वं सदैव श्रीदत्तास्मान् पाहि देवादिदेव भाव्राह्य क्लेशहारीं सुकीर्ते होराष्टा तुद्धरास्मान्नमस्ते त्वं नो माता त्वं पिता त्राता त्रातायोगक्षेमपृत्सद्गुरुत्वम् ं सर्वस्वं नो प्रभो विश्वमूर्ते घोरात्पष्टातुद्धरास्मान्नमस्ते पापं पापम् व्याधिमाधिं च दैन्यम् ीतिं क्लीतं त्वं हराशित्वदन्यं त्राकारं वीक्ष ईशास्तजूर्ते होरात्मता उद्धरात्मान् नमस्ते नान्यश्राता नापि दाता न भर्ता त्वत्तो देव त्वं शरण्योकहर्ता पूर्वात्रे यानुग्रहं पूर्णराते होरात्कष्टा तु धर्मे प्रीतिं सन्मतिं देवभक्तिं सत्सङ्गाप्तिं देहि मुक्तिं च भुक्तिं भावासक्तिं चाखिलानन्दमूर्ते होरात्पता तुस्मा लोकपञ्चकमेतद्यो लोकमङ्गलवर्धनं प्रपठे भक्त्या स श्रीदत्तप्रियो भू इति श्री श्रीमत्परमहंसदे राजकाचार्य श्रीमद्वासुदेवानन्दस्रकृतिवर्जितं सम्पूर्णम् श्रीं पविरुचरणार्पणमस्ते